एकादशस्कन्धः अथैकोनत्रिंशोऽध्यायः 29 chapter from sloka 26 य एतन्मम भक्तेषु सम्प्रज्ञात् सुपुष्कलम् एतन्मम भक्तेषु सम्प्रज्ञात् सुपुष्कलम् एतन्मम भक्तेषु सम्प्रज्ञात् सुपुष्कलम् सत्येऽहं ब्रह्मदायस्य ददामि आत्मानमात्मना तस्याहं ब्रह्मदायस्य ददामि आत्मानमात्मना तस्याहं ब्रह्मदायस्य ददामि आत्मानमात्मना एतन्मम भक्तेषु सम्प्रज्ञात् सुपुष्कलम् तस्याहं ब्रह्मदायस्य ददामि ददामि आत्मानमात्मना ददामि आत्मानमात्मना तत्समधीत पवित्रं परमं शुचि एतत्समधीत पवित्रं परमं शुचि एतत्समधीत पवित्रं परमं शुचि तदाहरहर्मां ज्ञानदीपेन दर्शयन् ज्ञानदीपेन दर्शयन् ज्ञानदीपेन दर्शयन् य एतत्समधीत पवित्रं परमं शुचि ज्ञानदीपेन दर्शयन् श्रद्धया नित्यम् अव्यग्र शृणुयान् नरः नित्यम् अव्यग्रश्रयान् नरः श्रद्धया नित्यम् अव्यग्रश्रयान् नरः भक्तिं परां कुर्वन् कर्मभिर्न स बध्यते मयि भक्तिं परां कुर्वन् कर्मभिर्न स बध्यते मयि भक्तिं परां कुर्वन् कर्मभिर्न स बध्यते य एतत्श्रद्धया नित्यम् अव्यग्रशृणुयान् नरः मयि भक्तिं परां कुर्वन् कर्मभिर्न स बध्यते अभ्युद्धवत्वया ब्रह्म सखे समवधारितम् ब्रह्मा सखे समवधारितम् अवद्युद्धवत्वया ब्रह्मा सखे समवधारितम् वपुते विगतो मोहः शोकस्यासौ मनोभवः विगतो शोकश्चासो मनोभवः अविते विगतो मोहः शोकश्चासो मनोभवः अभ्युद्धवत्वया ब्रह्मा सखे समवधारितम् अविते विगतो मोहः शोकश्चासो मनोभवः तत्त्वयादाम्बिकाय नास्तिकाय शठाय च वपुषोरभक्ताय दुर्विनीताय दीयदा भक्ताय दुर्विनीताय दीयता भक्ताय दुर्विनीताय दीयता नैतत्त्वया दाम्भिकाय नास्तिकाय शठाय अशुश्रूषोरभक्ताय दुर्विनीताय दीयता दोषैर्विहीनाय ब्रह्मण्याय प्रियाय च एतैर्दोषविहीनाय ब्रह्मण्याय प्रियाय च एतैर्दोषैर्विहीनाय ब्रह्मण्याय प्रियाय च शुचये ब्रूयात् भक्तिः स्यात् शूद्रयोषिता शूद्रयोषिता
प्रियाय च साधवे शुचये ब्रूयात् भक्तिः स्यात् क्षेययोषिताम् तद्विज्ञाय जिज्ञासोः ज्ञातव्यम् अवशिष्यते तद्विज्ञाय जिज्ञासोः ज्ञातव्यम् अवशिष्यते नैतद्विज्ञाय जिज्ञासोः ज्ञातव्यम् अवशिष्यते पीयूषममृतम् पातव्यम् नावशिष्यते पातव्यम् नावशिष्यते पीत्वापीयोषमृतम् पातव्यम् नावशिष्यते नैतद्विज्ञाय जिज्ञासोः ज्ञातव्यम् अवशिष्यते पीत्वापीयोषमृतम् पातव्यम् नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायाम् दण्डधारणे कर्मणि योगे च वार्तायाम् दण्डधारणे ज्ञाने कर्मणि योगे च वार्तायाम् दण्डधारणे यावानर्थो नृणां तात तावान् तेऽहं चतुर्विधः यावानर्थोऽनृणान्तावास्तेऽहं चतुर्विधः यावानर्थोऽनृणान्तावास्तेऽहं चतुर्विधः ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे यावानर्थोऽनृणान्तावास्तेऽहं चतुर्विधः यदा त्यक्तसमस्तकर्म मर्त्यो यदा त्यक्तसमस्तकर्म मर्त्यो यदा त्यक्तसमस्तकर्म आत्मा विचिकीर्षितो मे निवेदितात्मा विचिकीर्षितो मे निवेदितात्मा विचिकीर्षितो मे तदामृतत्वं प्रतिपद्यमानः परामृतत्वं प्रतिपद्यमानः परामृतत्वं प्रतिपद्यमानः आत्मभूयाय च कल्पते वै भूयाय च कल्पते वै मया भूयाय च कल्पते वै मर्त्यो यदा त्यक्तसमस्तकर्म निवेदितात्मा विचिकीर्षितो मे तदामृतत्वं प्रतिपद्यमानः मयात्मभूयाय च कल्पते वै उवाच उवाच शेषको उवाच मादर्शितयोगमार्गः मादर्शितयोगमार्गः स एव मादर्शितयोगमार्गः श्लोकवचो निशम्य श्लोकवचो निशम्य श्लोकवचो निशम्य पद्माञ्जलि प्रीत्युपरुद्धकण्ठो विदूचेषु परिप्लुताक्षः श्रीशुको उवाच स एव मादर्शितयोगमार्गः ततोऽप्रमश्लोकवचो निशम्य बद्धाञ्जलिप्रीत्युपरुद्धकण्ठो न किञ्चिदूचेषु परिप्लुताक्षः विस्तभ्य चित्तं प्रणयावघूर्णम् विष्टभ्यचित्तं प्रणयामघूर्णम् राजन् बहुमन्यमानः धैर्येण राजन् बहुमन्यमानः यदुप्रवीरम् कृताञ्जलिर्वाहयगुप्रवीरम् कृताञ्जलिर्वाहयगुप्रवीरम्
जलिप्राययुक्तवीरम् चरणारविन्दम् श्वेष्टादृशंसरणारविन्दम् विस्तभ्य चित्तम् प्रणयामघूर्णम् धैर्येण राजन्नो मन्यमानः कृताञ्जलिप्राययुक्तवीरम् श्वेष्टादृशंसरणारविन्दम् उद्धव उवाच उद्धव उवाच विद्रावितो मोहमहन्धकारः विद्रावितो मोहमहान्धकारः यत्कृतो मे तव सन्निधानात् आश्रितो मे तव सन्निधानात् याश्रितो मे तव सन्निधानात् किं नु समीपगस्य विभावसो किं नु समीपगस्य विभावसो किं नु समीपगस्य शीतं तमोभिः प्रभवन्त्यजाद्य शीतं तमोभिः प्रभवन्त्यजाद्य शीतं तमोभिः प्रभवन्त्यजाद्य उद्धव उवाच विद्रावितो मोहमहान्धकारः य आश्रितो मे तव सन्निधानात् इयावसो किं न समीपगस्य शीतं तमोभिः प्रभवन्त्यजाद्य अर्पितो मे भवतानुकम्पिना अर्पितो मे भवतानुकम्पिना प्रजर्पितो मे भवतानुकम्पिना हृदयाय विज्ञानमय प्रदीपः भृत्याय विज्ञाय प्रदीपः भृत्याय विज्ञानमय प्रदीपः कृतज्ञः तव पादमूलम् कृतज्ञः तव पादमूलम् हित्वा कृतज्ञः तव पादमूलम् समीया चरणं त्वदीयम् प्रत्यर्पितो मे भवतानुकम्पिना भृत्याय विज्ञानमयः प्रदीपः हित्वा कृतज्ञः तव पादमूलम् को नत्समीयाच्छरणं त्वदीयम् वृक्णश्च मे सुदृढस्नेहपाशः वृष्टि अन्धकसात्वतेषु सृष्टिविवृद्धये त्वया स्वमायया ह्यात्मसुबोधयेतिना निबोधु ते महायोगिं प्रपन्नशाधना नमोस्तुते महायोगिं प्रपन्नमनुशाधिमा नमोस्तुते महायोगिं प्रपन्नमनुशाधिमा चरणभोजेरति स्यात् अनपागिनी त्वच्छरणाम्भोजेरति स्यात् अनपागिनी यथा त्वच्छरणाम्भोजेरति स्यात् अनपागिनी नमोस्तुते महायोगिं प्रपन्नमनुशाधिमा यथा त्वच्छरणाम्भोजेरति स्यात्
श्रीभगवानुवाच उद्धव मयादिष्टः पदव्याख्यं ममाश्रमम् पादतीर्थोदे स्नान उपस्पर्शने शुचिः श्रीभगवानुवाच गच्छ उद्धवमयादिष्टः तत्र मत्पादतीर्थोऽये स्नानोपस्पर्शने शुचिः विष्टयालकनन्दाय विदूताशेषकल्मषः ईशयालकनन्दाय विदूताशेषकल्मषः ईक्षयालकनन्दाय विदूताशेषकल्मषः वल्कलान्यङ्ग वन्यभुक्सुकनिस्पृहः वसानोऽवल्कलान्यङ्ग वन्यभुक्सुकनिस्पृहः वसानोऽवल्कलान्यङ्ग वन्यभुक्सुकनिस्पृहः ईक्षयालकनन्दाय विदूताशेषकल्मषः वसानोऽवल्कलान्यङ्ग वन्यभुक्सुकनिस्पृहः द्वन्द्वमात्राणां सुशीलः संयतेन्द्रियः द्वन्द्वमात्राणां सुशीलः संयतेन्द्रियः इति द्वन्द्वमात्राणां सुशीलः संयतेन्द्रियः समाहितधिया ज्ञानविज्ञानसंयुतः समाहितधिया ज्ञानविज्ञानसंयुतः शान्तः समाहितधिया ज्ञानविज्ञानसंयुतः इतिक्षुः द्वन्द्वमात्राणां सुशीलः संयतेन्द्रियः शान्तः समाहितधिया ज्ञानविज्ञानसंयुतः मत्तोऽनुशिक्षितं यत्ते विविक्तम् अनुभावयन् शिक्षितं विविक्तम् अनुभावयन् शिक्षितं यत्ते विविक्तम् अनुभावयन् निरावेशितवाचित्तः मद्धर्मनिरतो भव चित्तः मद्धर्मनिरतो भव मय्यावेशितः मद्धर्मनिरतो भव जगतिस्रः मामेष्यसि ततः परम् मामेष्यसि ततः परम् अतिव्रजगतिस्तिस्रः मामेष्यसि ततः परम् मत्तोऽनुशिक्षितं यत्ते विविक्तम् अनुभावयन् मय्यावेशितः मद्धर्मनिरतो भव अतिव्रजगतिस्तिस्रः मामेष्यसि ततः परम् उवाच श्रीशुकोवाच एव मुक्तो हरिमेधसा उद्धवः मुक्तो हरिमेधसा उद्धवः स एव मुक्तो हरिमेधसा उद्धवः प्रदक्षिणं तं परिसृत्य पादयोः तं परिसृत्य पादयोः
प्रदक्षिणन्तं परिसृत्य पादयोः आर्द्रदीनि शिरोनिधाय शुकलाभिराद्रधीः शिरोनिधाय शुकलाभिराद्रधीः तद्वन्द्वपरोऽप्यवक्रमे श्रीशुक उवाच स एव मुक्तो हरिमेधसा उद्धवः प्रदक्षिणं तं परिसृत्य पादयोः शिरोनिधाय शुकलाभिराद्रधीः निशिशितन्वपरोऽप्यपक्रमे विधाय परोपि उपक्रमे சேர்ந்து சொல்லு शिरोनिधाय शुकलाभिराद्रधीः स्नेहवियोगकातरः सुदुस्त्यजस्नेहवियोगकातरः वंस्तं परिहातु मातुरः शक्नुवंस्तं परिहातु मातरः न शक्नुवंस्तं परिहातु मातरः ययौ मूर्धनि भर्तृपादुके भर्तृपादुके कृच्छ्रं ययोर्धनि भर्तृपादुके नमस्कृत्य ययौ पुनः पुनः बिभ्रन्नमस्कृत्य ययो पुनः पुनः बिभ्रन्नमस्कृत्य ययो पुनः पुनः सुदुस्त्यजस्नेहवियोगकातरः न शक्नुवंस्तं परिहातु मातुरः कृच्छ्रं ययो मूर्धनि भर्तृपादुके बिभ्रन्नमस्कृत्य ययो पुनः पुनः तमन्तर्हृदि सन्निवेश्य ततस्तमन्तर्हृदि सन्निवेश भगवतो विशालाम् महाभागवतो विशाला गतो महाभागवतो विशाला उपदिष्टां जगदेकबन्धुना यथोपदिष्टां जगदेकबन्धुना यथोपदिष्टां जगदेकबन्धुना तपस्समास्ताय हरेरगाद्गतिम् तपस्समास्ताय हरेरगाद्गतिम् तपस्समास्ताय हरेरगाद्गतिम् ततस्तमन्तर्हृदि सन्निवेश्य ततो महाभागवतो विशाला यथोपदिष्टां जगदेकबन्धुना तपस्समास्ताय हरेरगाद्गतिम् आनन्दसमुद्रसम्भृतम् एतदानन्दसमुद्रसम्भृतम् एतदानन्दसमुद्रसम्भृतम् ज्ञानामृतं भागवताय भाषितम् ज्ञानामृतं भागवताय भाषितम् ज्ञानामृतं भागवताय भाषितम् योगेश्वर सेविताङ्घ्रिणा कृष्णेन योगेश्वर सेविताङ्घ्रिणा कृष्णेन योगेश्वर सेविताङ्घ्रिणा श्रद्धया सेव्य जगद्विमुच्यते श्रद्धया सेव्य जगद्विमुच्यते सच्छ्रद्धया सेव्य जगद्विमुच्यते एतदानन्दसमुद्रसम्भृतम् ज्ञानामृतं भागवताय भाषितम्
विद्यते भवभयमपहन्तुं ज्ञानविज्ञानसारम् ज्ञानविज्ञानसारम् भवभयमपहन्तुं ज्ञानविज्ञानसारम् निगमकृदुपजग्ने भृङ्गवद्वेदसारम् अमृतमुदतितः चापाय यद्भृत्यवर्गान् अमृतमुदतितश्चापाय यद्भृत्यवर्गान् वृषभमाद्यं कृष्णसंज्ञं नतोऽस्मि भवभयमपहन्तुं ज्ञानविज्ञानसारम् निगमकृदुपजग्रे भगवद्वेदसारम् अमृतमुदधिरसंस्थापाय यद्भृत्यवर्गान् पुरुषं समाजं कृष्णसंगं नतोऽस्मि भवभयमपहन्तुं ज्ञानविज्ञानसारम् निगमकृदुपजग्रे भृङ्गवद्वेदसारम् अमृतमुदतितश्चापाय यद्भृत्यवर्गान् पुरुषं ऋषभमाद्यं कृष्णसंज्ञं नतोऽस्मि भवभयमपहन्तुं ज्ञानविज्ञानसारम् निगमकृदुपजग्रे भृङ्गवद्वेदसारम् अमृतमुदतितश्चापाय यद्भृत्यवर्गान् पुरुषं समाद्यं कृष्णसंज्ञं नतोऽस्मि श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे 39 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 39 इति श्रीमद्भागवते